बभूव पद्माक्षः सप्तद्वीपेश्वरो महान् यध्यात्वा पठनात् ब्रह्मा ज्ञानवान् शक्तिमान् प्रभुः शिवो बभूव सर्वज्ञः योगिनां च गुरुर्यतिः शिवतुल्यो गौतमश्च बभूव मुनिसत्तमः यतो बभूव पद्माक्षः सप्तद्वीपेश्वरो जयी ब्रह्माण्डव्ययस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवी दुर्गतिनाशिनी ब्रह्माण्डव्ययेष्वेव विनियोगः प्रकीर्तितः पुण्यजीवश्च महतां कवचं परमाद्भुतं दुर्गा दुर्गतिनाशिन्यै स्वाहा मे पातु मस्तकम् ह्रीं मे पातु कपालं च ऐं ह्रीं श्रीं पातु लोचने पातु मे कर्ण